जय माँ कुलदेवी। कर्ज बढ़ता जा रहा है, कानूनी झगड़े थमने का नाम नहीं ले रहे। हर रास्ता अपनाया पर समाधान अब भी दूर है। तब आश्रय है माँ कुलदेवी का। कुलदेवी ऋण मोचन स्तोत्र। यह पाठ कुल की रक्षा करता है, कर्ज, विवाद, मुकदमे और आर्थिक बोझ से मुक्ति दिलाता है। श्रद्धा से सुने, माँ कुलदेवी की कृपा जरूर होगी। श्री कुलदेवी ऋणमोचन स्तोत्रम्। नमः श्रियै कुलक्षेत्रे महाशक्त्यै नमो नमः। ऋणग्रस्तं मां रक्षस्व, त्राहि त्राहि दिनेश्वरी। जन्मजाता ऋणान् सर्वान्, पीडां दारिद्र्यजं तथा। कुलदेवी त्वया नाशं, प्राप्नुयां निर्व्यथां सुखं। ऋणदोषसमुत्पन्नं, सन्तापं हृदि संस्थितं। दग्धुमिच्छाम्यहं देवी, कृपां कुरु नमोऽस्तु ते। न मां रोगो न दैन्यं च, न च शोकः प्रपद्यते। ऋणमोचनमित्युक्तं कुलदेव्याः प्रभावतः। द्रव्यहानिर्न जायेत, न च व्ययभयं मम। त्वत्पादपद्मसेवाया दत्तं सर्वं समृद्धये। कुलसंरक्षणं नित्यं, ऋणविनाशनं तथा। सर्वाभीष्टप्रदात्री त्वं, नमस्ते मातरं मुदा। व्यापारी विघ्ननाशं च, ऋणदातॄणां शमं तथा। त्वद्भक्तानां च सौख्यं स्यात्, देहि श्रीं मम सर्वदा। एकवाक्येन देहि त्वं मम सर्वं मनोरथं। ऋणग्रस्तोऽहमद्यैव, त्रातव्यं कुलदैवते। नमो देवि जगद्धात्री, कष्टहारिणि मातरः। ऋणमोचनशक्ति त्वं, सर्वत्र विजयं ददाः। स्तोत्रं यः पठते भक्त्या, ऋणदोषविनाशनं। कुलदेव्याः प्रसादेन, धनधान्यसमृद्धिमान्। नमः श्रियै कुलक्षेत्रे महाशक्त्यै नमो नमः। ऋणग्रस्तं मां रक्षस्व, त्राहि त्राहि दिनेश्वरी। जन्मजाता ऋणान् सर्वान्, पीडां दारिद्र्यजं तथा। कुलदेवी त्वया नाशं, प्राप्नुयां निर्व्यथां सुखं। ऋणदोषसमुत्पन्नं, सन्तापं हृदि संस्थितं। दग्धुमिच्छाम्यहं देवी, कृपां कुरु नमोऽस्तु ते। न मां रोगो न दैन्यं च, न च शोकः प्रपद्यते। ऋणमोचनमित्युक्तं कुलदेव्याः प्रभावतः। द्रव्यहानिर्न जायेत, न च व्ययभयं मम। त्वत्पादपद्मसेवाया दत्तं सर्वं समृद्धये। कुलसंरक्षणं नित्यं, ऋणविनाशनं तथा। सर्वाभीष्टप्रदात्री त्वं, नमस्ते मातरं मुदा। व्यापारी विघ्ननाशं च, ऋणदातॄणां शमं तथा। त्वद्भक्तानां च सौख्यं स्यात्, देहि श्रीं मम सर्वदा। एकवाक्येन देहि त्वं मम सर्वं मनोरथं। ऋणग्रस्तोऽहमद्यैव, त्रातव्यं कुलदैवते। नमो देवि जगद्धात्री, कष्टहारिणि मातरः। ऋणमोचनशक्ति त्वं, सर्वत्र विजयं ददाः। स्तोत्रं यः पठते भक्त्या, ऋणदोषविनाशनं। कुलदेव्याः प्रसादेन, धनधान्यसमृद्धिमान्। नमः श्रियै कुलक्षेत्रे महाशक्त्यै नमो नमः। ऋणग्रस्तं मां रक्षस्व, त्राहि त्राहि दिनेश्वरी। जन्मजाता ऋणान् सर्वान्,
पीडां दारिद्र्यजं तथा कुलदेवी त्वया नाशं प्राप्नुयां निर्व्यथां सुखं ऋणदोषसमुत्पन्नं सन्तापं हृदि संस्थितं दग्धुमिच्छाम्यहं देवी कृपां कुरु नमोऽस्तु ते न मां रोगो न दैन्यं च न च शोकः प्रपद्यते ऋणमोचनमित्युक्तं कुलदेव्याः प्रभावतः द्रव्यहानिर्न जायेत न च व्ययभयं मम त्वत्पादपद्मसेवाया दत्तं सर्वं समृद्धये कुलसंरक्षणं नित्यं ऋणविनाशनं तथा सर्वाभीष्टप्रदात्री त्वं नमस्ते मातरं मुदा व्यापारे विघ्ननाशं च ऋणदातॄणां शमं तथा त्वद्भक्तानां च सौख्यं स्यात् देहि श्रीं मम सर्वदा एकवाक्येन देहि त्वं मम सर्वं मनोरथं ऋणग्रस्तोऽहमद्यैव त्रातव्यं कुलदैवते नमो देवि जगद्धात्री कष्टहारिणि मातरः ऋणमोचनशक्ति त्वं सर्वत्र विजयं ददाः स्तोत्रं यः पठते भक्त्या ऋणदोषविनाशनं कुलदेव्याः प्रसादेन धनधान्यसमृद्धिमान् नमः श्रियै कुलक्षेत्रे महाशक्त्यै नमो नमः ऋणग्रस्तं मां रक्षस्व त्राहि त्राहि दिनेश्वरी जन्मजाता ऋणान् सर्वान् पीडां दारिद्र्यजं तथा कुलदेवी त्वया नाशं प्राप्नुयां निर्व्यथां सुखं ऋणदोषसमुत्पन्नं सन्तापं हृदि संस्थितं दग्धुमिच्छाम्यहं देवी कृपां कुरु नमोऽस्तु ते न मां रोगो न दैन्यं च न च शोकः प्रपद्यते ऋणमोचनमित्युक्तं कुलदेव्याः प्रभावतः द्रव्यहानिर्न जायेत न च व्ययभयं मम त्वत्पादपद्मसेवाया दत्तं सर्वं समृद्धये कुलसंरक्षणं नित्यं ऋणविनाशनं तथा सर्वाभीष्टप्रदात्री त्वं नमस्ते मातरं मुदा व्यापारे विघ्ननाशं च ऋणदातॄणां शमं तथा त्वद्भक्तानां च सौख्यं स्यात् देहि श्रीं मम सर्वदा एकवाक्येन देहि त्वं मम सर्वं मनोरथं ऋणग्रस्तोऽहमद्यैव त्रातव्यं कुलदैवते नमो देवि जगद्धात्री कष्टहारिणि मातरः ऋणमोचनशक्ति त्वं सर्वत्र विजयं ददाः स्तोत्रं यः पठते भक्त्या ऋणदोषविनाशनं कुलदेव्याः प्रसादेन धनधान्यसमृद्धिमान् नमः श्रियै कुलक्षेत्रे महाशक्त्यै नमो नमः ऋणग्रस्तं मां रक्षस्व त्राहि त्राहि दिनेश्वरी जन्मजाता ऋणान् सर्वान् पीडां दारिद्र्यजं तथा कुलदेवी त्वया नाशं प्राप्नुयां निर्व्यथां सुखं ऋणदोषसमुत्पन्नं सन्तापं हृदि संस्थितं दग्धुमिच्छाम्यहं देवी कृपां कुरु नमोऽस्तु ते न मां रोगो न दैन्यं च न च शोकः प्रपद्यते ऋणमोचनमित्युक्तं कुलदेव्याः प्रभावतः द्रव्यहानिर्न जायेत न च व्ययभयं मम त्वत्पादपद्मसेवाया दत्तं सर्वं समृद्धये कुलसंरक्षणं नित्यं ऋणविनाशनं तथा सर्वाभीष्टप्रदात्री त्वं
नमस्ते मातरं मुदा व्यापारी विघ्ननाशं च ऋणदातॄणां शमं तथा त्वद्भक्तानां च सौख्यं स्यात् देहि श्रीं मम सर्वदा एकवाक्येन देहि त्वं मम सर्वं मनोरथं ऋणग्रस्तोऽहमद्यैव त्रातव्यं कुलदैवते नमो देवि जगद्धात्री कष्टहारिणि मातरः ऋणमोचनशक्ति त्वं सर्वत्र विजयं ददाः स्तोत्रं यः पठते भक्त्या ऋणदोषविनाशनं कुलदेव्याः प्रसादेन धनधान्यसमृद्धिमान् नमः श्रियै कुलक्षेत्रे महाशक्त्यै नमो नमः ऋणग्रस्तं मां रक्षस्व त्राहि त्राहि दिनेश्वरी जन्मजाता ऋणान् सर्वान् पीडां दारिद्र्यजं तथा कुलदेवी त्वया नाशं प्राप्नुयां निर्व्यथां सुखं ऋणदोषसमुत्पन्नं सन्तापं हृदि संस्थितं दग्धुमिच्छाम्यहं देवी कृपां कुरु नमोऽस्तु ते न मां रोगो न दैन्यं च न च शोकः प्रपद्यते ऋणमोचनमित्युक्तं कुलदेव्याः प्रभावतः द्रव्यहानिर्न जायेत न च व्ययभयं मम त्वत्पादपद्मसेवाया दत्तं सर्वं समृद्धये कुलसंरक्षणं नित्यं ऋणविनाशनं तथा सर्वाभीष्टप्रदात्री त्वं नमस्ते मातरं मुदा व्यापारी विघ्ननाशं च ऋणदातॄणां शमं तथा त्वद्भक्तानां च सौख्यं स्यात् देहि श्रीं मम सर्वदा एकवाक्येन देहि त्वं मम सर्वं मनोरथं ऋणग्रस्तोऽहमद्यैव त्रातव्यं कुलदैवते नमो देवि जगद्धात्री कष्टहारिणि मातरः ऋणमोचनशक्ति त्वं सर्वत्र विजयं ददाः स्तोत्रं यः पठते भक्त्या ऋणदोषविनाशनं कुलदेव्याः प्रसादेन धनधान्यसमृद्धिमान् नमः श्रियै कुलक्षेत्रे महाशक्त्यै नमो नमः ऋणग्रस्तं मां रक्षस्व त्राहि त्राहि दिनेश्वरी जन्मजाता ऋणान् सर्वान् पीडां दारिद्र्यजं तथा कुलदेवी त्वया नाशं प्राप्नुयां निर्व्यथां सुखं ऋणदोषसमुत्पन्नं सन्तापं हृदि संस्थितं दग्धुमिच्छाम्यहं देवी कृपां कुरु नमोऽस्तु ते न मां रोगो न दैन्यं च न च शोकः प्रपद्यते ऋणमोचनमित्युक्तं कुलदेव्याः प्रभावतः द्रव्यहानिर्न जायेत न च व्ययभयं मम त्वत्पादपद्मसेवाया दत्तं सर्वं समृद्धये कुलसंरक्षणं नित्यं ऋणविनाशनं तथा सर्वाभीष्टप्रदात्री त्वं नमस्ते मातरं मुदा व्यापारी विघ्ननाशं च ऋणदातॄणां शमं तथा त्वद्भक्तानां च सौख्यं स्यात् देहि श्रीं मम सर्वदा एकवाक्येन देहि त्वं मम सर्वं मनोरथं ऋणग्रस्तोऽहमद्यैव त्रातव्यं कुलदैवते नमो देवि जगद्धात्री कष्टहारिणि मातरः ऋणमोचनशक्ति त्वं सर्वत्र विजयं ददाः स्तोत्रं यः पठते भक्त्या ऋणदोषविनाशनं कुलदेव्याः प्रसादेन धनधान्यसमृद्धिमान् नमः श्रियै कुलक्षेत्रे
महाशक्त्यै नमो नमः। ऋणग्रस्तं मां रक्षस्व त्राहि त्राहि दिनेश्वरी। जन्मजाता ऋणान् सर्वान् पीडां दारिद्र्यजं तथा कुलदेवी त्वया नाशं प्राप्नुयां निर्व्यथां सुखं। ऋणदोषसमुत्पन्नं सन्तापं हृदि संस्थितं दग्धुमिच्छाम्यहं देवी कृपां कुरु नमोऽस्तु ते। न मां रोगो न दैन्यं च न च शोकः प्रपद्यते। ऋणमोचनमित्युक्तं कुलदेव्याः प्रभावतः द्रव्यहानिर्न जायेत न च व्ययभयं मम। त्वत्पादपद्मसेवाया दत्तं सर्वं समृद्धये। कुलसंरक्षणं नित्यं ऋणविनाशनं तथा सर्वाभीष्टप्रदात्री त्वं नमस्ते मातरं मुदा। व्यापारी विघ्ननाशं च ऋणदातॄणां शमं तथा त्वद्भक्तानां च सौख्यं स्यात् देहि श्रीं मम सर्वदा। एकवाक्येन देहि त्वं मम सर्वं मनोरथं। ऋणग्रस्तोऽहमद्यैव त्रातव्यं कुलदैवते। नमो देवि जगद्धात्री कष्टहारिणि मातरः। ऋणमोचनशक्ति त्वं सर्वत्र विजयं ददाः। स्तोत्रं यः पठते भक्त्या ऋणदोषविनाशनं कुलदेव्याः प्रसादेन धनधान्यसमृद्धिमान्। नमः श्रियै कुलक्षेत्रे महाशक्त्यै नमो नमः। ऋणग्रस्तं मां रक्षस्व त्राहि त्राहि दिनेश्वरी। जन्मजाता ऋणान् सर्वान् पीडां दारिद्र्यजं तथा कुलदेवी त्वया नाशं प्राप्नुयां निर्व्यथां सुखं। ऋणदोषसमुत्पन्नं सन्तापं हृदि संस्थितं दग्धुमिच्छाम्यहं देवी कृपां कुरु नमोऽस्तु ते। न मां रोगो न दैन्यं च न च शोकः प्रपद्यते। ऋणमोचनमित्युक्तं कुलदेव्याः प्रभावतः द्रव्यहानिर्न जायेत न च व्ययभयं मम। त्वत्पादपद्मसेवाया दत्तं सर्वं समृद्धये। कुलसंरक्षणं नित्यं ऋणविनाशनं तथा सर्वाभीष्टप्रदात्री त्वं नमस्ते मातरं मुदा। व्यापारी विघ्ननाशं च ऋणदातॄणां शमं तथा त्वद्भक्तानां च सौख्यं स्यात् देहि श्रीं मम सर्वदा। एकवाक्येन देहि त्वं मम सर्वं मनोरथं। ऋणग्रस्तोऽहमद्यैव त्रातव्यं कुलदैवते। नमो देवि जगद्धात्री कष्टहारिणि मातरः। ऋणमोचनशक्ति त्वं सर्वत्र विजयं ददाः। स्तोत्रं यः पठते भक्त्या ऋणदोषविनाशनं कुलदेव्याः प्रसादेन धनधान्यसमृद्धिमान्। नमः श्रियै कुलक्षेत्रे महाशक्त्यै नमो नमः। ऋणग्रस्तं मां रक्षस्व त्राहि त्राहि दिनेश्वरी। जन्मजाता ऋणान् सर्वान् पीडां दारिद्र्यजं तथा कुलदेवी त्वया नाशं प्राप्नुयां निर्व्यथां सुखं। ऋणदोषसमुत्पन्नं सन्तापं हृदि संस्थितं दग्धुमिच्छाम्यहं देवी कृपां कुरु नमोऽस्तु ते। न मां रोगो न दैन्यं च न च शोकः प्रपद्यते। ऋणमोचनमित्युक्तं कुलदेव्याः प्रभावतः द्रव्यहानिर्न जायेत न च व्ययभयं मम।
त्वत्पादपद्मसेवाया दत्तं सर्वं समृद्धये कुलसंरक्षणं नित्यं ऋणविनाशनं तथा सर्वाभीष्टप्रदात्री त्वं नमस्ते मातरं मुदा व्यापारी विघ्ननाशं च ऋणदातॄणां शमं तथा त्वद्भक्तानां च सौख्यं स्यात् देहि श्रीं मम सर्वदा एकवाक्येन देहि त्वं मम सर्वं मनोरथं ऋणग्रस्तोऽहमद्यैव त्रातव्यं कुलदैवते नमो देवि जगद्धात्री कष्टहारिणि मातरः ऋणमोचनशक्ति त्वं सर्वत्र विजयं ददाः स्तोत्रं यः पठते भक्त्या ऋणदोषविनाशनं कुलदेव्याः प्रसादेन धनधान्यसमृद्धिमान् नमः श्रियै कुलक्षेत्रे महाशक्त्यै नमो नमः ऋणग्रस्तं मां रक्षस्व त्राहि त्राहि दिनेश्वरी जन्मजाता ऋणान् सर्वान् पीडां दारिद्र्यजं तथा कुलदेवी त्वया नाशं प्राप्नुयां निर्व्यथां सुखं ऋणदोषसमुत्पन्नं सन्तापं हृदि संस्थितं दग्धुमिच्छाम्यहं देवी कृपां कुरु नमोऽस्तु ते न मां रोगो न दैन्यं च न च शोकः प्रपद्यते ऋणमोचनमित्युक्तं कुलदेव्याः प्रभावतः द्रव्यहानिर्न जायेत न च व्ययभयं मम त्वत्पादपद्मसेवाया दत्तं सर्वं समृद्धये कुलसंरक्षणं नित्यं ऋणविनाशनं तथा सर्वाभीष्टप्रदात्री त्वं नमस्ते मातरं मुदा व्यापारी विघ्ननाशं च ऋणदातॄणां शमं तथा त्वद्भक्तानां च सौख्यं स्यात् देहि श्रीं मम सर्वदा एकवाक्येन देहि त्वं मम सर्वं मनोरथं ऋणग्रस्तोऽहमद्यैव त्रातव्यं कुलदैवते नमो देवि जगद्धात्री कष्टहारिणि मातरः ऋणमोचनशक्ति त्वं सर्वत्र विजयं ददाः स्तोत्रं यः पठते भक्त्या ऋणदोषविनाशनं कुलदेव्याः प्रसादेन धनधान्यसमृद्धिमान् श्रीकुलदेवी ऋणमोचनस्तोत्रं श्रीकुलदेव्यार्पणमस्तु।